विघ्नेशाय नमः। सर्वसुखदायक सूर्यस्तोत्रम्। ॐ सप्तास्वं समारुह्य अरुणसार्थिमुत्तमम् श्वेतपदं धरं देवं त्वां सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्कासं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। लोहितस्वर्णसङ्कासं सर्वलोकपितामहम् सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम्। त्वं देव ईश्वरः सक्र ब्रह्म विष्णु महेश्वराट् परं धरं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहम्। त्वं देवलोककर्ता च कीर्त्यात्मा करणांसकम् तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। पृथिव्यप्तेजो वायुश्चात्मात्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयम् जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनम् धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि संक्रान्त्ययुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाजपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः प्रदाने पितॄणां च समुद्धरणम् दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वर समोपेतो सोमनाथस्तथैव च कैदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यम् एकचित्तः समाहितः दुःखदारिद्र्य निर्मुक्तः सूर्यलोकं स गच्छति। इति सूर्यस्तोत्रं सम्पूर्णम्।